वराहपुराणम् अष्टनवतितमोऽध्यायः अथ पर्वाध्यायः कुटारेण दर्भाणुधृतावथ सत्यतपसोऽङ्गुल्याश्चिन्नाय निःसृतम् भस्मावलोक्य केनापि किन्नरेण विज्ञापितयोरिन्द्रविष्णोरस्मै वरप्रदानम् सत्यतपोरुणिमुक्तिः। दरण्युवाच योऽसौ सत्यतपानाम लुब्धो भूत्वा द्विजो बभौ येनारुणिर्व्याघ्रभयात् रक्षितो य स्वशक्तितः दुर्वासा संश्रुतार्तश्च हिमवन्तं न गम्ययौ तस्योपरि महच्चित्रं भवति ते त्वयेरितम् कीदृशं तन्ममाचक्ष्व महत्कौतूहलं विभो। श्रीवराह उवाच स हि सत्यतपापूर्वं भृगुवंशोद्भवो द्विजः दस्युसंसर्गसम्भूत दस्युवत्समजायत ततःकालेन महता ऋषे सङ्गात् पुनर्द्विजः बभौ दुर्वाससा सम्यक् बोधितश्च विशेषतः हिमाद्रेरुत्तरे पादे पुष्यभद्रा नदी शुभा तस्यास्तीरे शिलादिव्या नाम्ना चित्र शिलाधरे न्यघ्रोदश्च महांस्तत्र नाम्ना भद्रो महावटः तत्र सत्यतपास्तित्वा तपःकुर्वन् महातपाः स कदाचित् कुठारेण चकर्त समेध किल चिच्चेदचाङ्गुलिमेकां वामतर्जनिकां मुनिः चिन्नाय मङ्गुलौ तस्य भस्मचूर्णं भवत् किल नल्लोहितं न मांसं तु न मज्जा तत्र दृश्यते अङ्गुले सन्धिता तेन पूर्ववच्चाभवत् कृते तस्मिन् भद्रवटे चैकं मिथुनं किन्नरं स्थितम् रात्रौ सुप्तमृषेस्तस्य दृष्ट्वा तन्महदद्भुतम् प्रभाते विमले प्राप्तम् इन्द्रलोकमिति स्मृतिः अतीन्द्रेण सुरा सर्वे यक्षगन्धर्वकिन्नरैः पृष्टा किञ्चिदिहाश्चर्यम् अपूर्वं कथ्यतामिति तत्र रुद्रस्तरस्तीरे यदेतन्मिथुनं शुभम् स्थितं किन्नरयोस्तच्च वाक्यं चेदमुवाचः दृष्टं तु महदाश्चर्यम् पुष्यभद्रातटे शुभे यदेतत्सत्यतपसः सम ओच्चत्ततः शुभे दृष्टं किञ्चिदिहाश्चर्यं दृष्टिस्तु हिमवद्गिरौ
पुष्यभद्रा नदी तीरे महदाश्चर्यमुत्तमम् यदेतत्सत्यतपसः समोच्चस्ततशुभे श्रवणं भस्मनश्चैव श्रुतं सर्वं शशंसः तच्छ्रुत्वा सहसा शक्रो विस्मितो विष्णुमब्रवीत् आगच्छ विष्णो गच्छामो इमावत्पार्श्वमुत्तमम् तत्राश्चर्यमपूर्वं मे कथितं किन्नरेणः एवमुक्तस्ततो विष्णोर्वाराहं रूपमग्रहीत् मृगयुश्च तथैवेन्द्रो जग्मतुस्तं ऋषिं प्रति विष्णोर्वाराहरूपेण ऋषिदृष्टिपथे स्थितः भूत्वा दृश्योऽप्यदृश्योऽभूत् पुनरेव च दृश्यते तावदिन्द्रो धनुष्पाणे तीक्ष्णसायकध्रुग्वणे आगत्य सत्यतपतं ऋषिमेनमुवाचः भगवन्निह दृष्टस्ते वराह पृथुलो महान् येन तं हन्मे भृत्यानां पोषणाय महामुने एवमुक्तो मुनिस्तेन चिन्तयामास तत्क्षणात् यदि तं दर्शयाम यस्मै वराहं हन्यते तदा नो चेत् कुटुम्भ सुधयाम् पेदत्यस्य न संशयः जाया पुत्रसमायुक्तो लुब्धकोऽयं क्षुधान्वितः सश्शल्यश्च वराहोऽयं ममाश्रममुपागतः एवं गते तु किं कार्यम् अथासौ चिन्तयन् प्रभुः नाद्य गच्छत बुद्धिश्च क्षणात् तस्य व्यजायत दृष्टं चक्षुर्निहितं जङ्गमेषु जिह्वा वक्तुं मृगयो तद्विसृष्टम् जिह्वा वक्तुं मृगयो तद्विसृष्टम् द्रष्टुं चक्षुर्नास्ति जिह्वेह वक्तुं जिह्वाया स्यात्तत्त्वतोऽस्त्रीह चक्षुः एवं श्रुत्वा द्वावपि तस्य तुष्टौ इन्द्रा विष्णो दर्शयन्तौ स्वमूर्तिम् वाक्यं छेदमोचतुर्ब्रूहिणौ ते तुष्टौ धन्यं वरमेकं वदस्व तच्छ्रुत्वासौ सत्यतपा उवाच न चातिरिक्तोऽस्ति वरपृथिव्याम् यद्दृष्टो मे पुरतो देवदेवाः बलम्बरेणापि कृतार्थतासे तथापेघं ये सदा पर्वकाले विप्रा विप्राश्चार्चयन्तेह भक्त्या तेषां पापं नश्यतां मासमेकम् यत्सञ्चितं त्वेष एको वरोऽस्तु मुक्तिं चाहं व्रजामि ते द्वितीयोऽस्तु वरो मम तत् इत्युक्त्वा तु तौ देवौ द
दत्वा तस्यैव वरं शुभम् अदर्शनं गतौ देवो सोऽपि तत्र व्यवस्थितः लब्ध्वा वरं सत्यतपा ब्रह्मभूतो भवद्रुदि यावदास्ते शुभे देशे कृतकृत्यो महामुनिः तावत्तस्य गुरुस्तत्र द्वारुणे समदृश्यत पृथ्वीं प्रदक्षिणीकृत्य तीर्थहेतोर्विचक्षण तेन चासौ महाभक्त्या पूजितो मुनि पुङ्गवः पाद्याच्चमन गोदाने कृतासन परिग्रह ज्ञात्वा स शिष्यं सिद्धं तो तपसा दग्ध किल्बिषम् उवाच विनयापन्नं प्राञ्जलिं पुरतस्थितम् आरुणिर्वाच पुत्र सिद्धोऽसि तपसा ब्रह्मभूतोऽसि सुव्रत इदानीमात्मना सार्धं मुक्तिकालो मतोऽस्ति ते उत्तिष्ठ गम्यतां पुत्र मया सार्धं परं पदम् यद्गत्वा न पुनर्जन्म भवतीति न संशयः एवमुक्त्वा तु तौ सिद्धौ उभौ सत्यतपरुणी ज्ञात्वा नारायणं देवं तद्देहे तौ लयं गतौ यश्चापे शृणो यात्पादं पर्वाध्यायं सविस्तरम् श्रावयेद्वापि स नरो गतिमिष्टामवाप्नुयात् इति श्रीवराहपुराणे पर्वाध्यायो नाम अष्टनवतितमोऽध्यायः।